ఓం శ్రీ సాయిరామ్. భగవాన్ శ్రీ సత్యసాయి బాబా వారి దివ్య పాద పద్మాలకు శతకోటి ప్రణామాలు సమర్పించుకుంటూ ప్రేక్షక శ్రోతలందరికీ ఈనాటి వేదం శిక్షణా తరగతికి సాదరంగా ఆహ్వానం పలుకుతున్నాం. ఈనాడు మనం నేర్చుకోబోయే మంత్రం నారాయణ సూక్తం. కార్యక్రమాన్ని ప్రారంభించే ముందు గణపతి ప్రార్థనతో ప్రారంభించుకుందాం. गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ఓం. నేను ఒక్కొక్క లైన్ చెప్తాను, మీరు 2 సార్లు దాన్ని రిపీట్ చేయండి. ఓం ధాతా పురస్తాద్యముదా జహారా. ఓం धाता पुरस्ताद्यमुदा जहारा. ओम धाता पुरस्ताद्यमुदा जहारा. शक्रः प्रविद्वान् शक्रः प्रविद्वान् शक्रः प्रविद्वान् प्रदिशश्च तस्रः प्रदिशश्च तस्रः प्रदिशश्च तस्रः. शक्रः प्रविद्वान् प्रदिशश्च तस्रः शक्रः प्रविद्वान् प्रदिशश्च तस्रः शक्रः प्रविद्वान् प्रदिशश्च तस्रः. तमेवं विद्वान् तमेवं विद्वान् तमेवं विद्वान् अमृत इह भवति अमृत इह भवति अमृत इह भवति. तमेवं विद्वान् अमृत इह भवति तमेवं विद्वान् अमृत इह भवति तमेवं विद्वान् अमृत इह भवति. नान्यः पन्था नान्यः पन्था नान्यः पन्था अयनाय विद्यते अयनाय विद्यते अयनाय विद्यते. नान्यः पन्था अयनाय विद्यते नान्यः पन्था अयनाय विद्यते नान्यः पन्था अयनाय विद्यते. ఇక్కడ వరకు ఒకసారి కలిపి చెప్పుకుందాం. ఓం धाता पुरस्ताद्यमुदा जहारा. शक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्था अयनाय विद्यते. सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम्. विश्वन्नारायणं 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 देवमक्षरं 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 विश्वन्नारायणं देवमक्षरं विश्वन्नारायणं देवमक्षरं विश्वन्नारायणं देवमक्षरं. परमं पदं परमं पदं परमं पदं विश्वन्नारायणं देवमक्षरं परमं पदं विश्वं नारायणं देवमक्षरं परमं पदं विश्वं नारायणं देवमक्षरं परमं पदं. विश्वतः परमान्नित्यं विश्वतः परमान्नित्यं
विश्वतः परमान्नित्यम् विश्वन्नारायणगुं हरिं विश्वन्नारायणगुं हरिम् विश्वन्नारायणगुं हरिम् विश्वतः परमान्नित्यं विश्वन्नारायणगुं हरिं विश्वतः परमान्नित्यं विश्वं नारायणगुं हरिम् विश्वतः परमान्नित्यं विश्वं नारायणगुं हरिम् विश्वमेवेदं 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 पुरुषस्तद्विश्वमुपजीवति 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 विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगुं पतिं विश्वस्यात्मेश्वरगुं पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं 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 शिवमच्युतं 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 शाश्वतगुं शिवमच्युतं शाश्वतगुं शिवमच्युतं शाश्वतगुं शिवमच्युतं पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं नारायणं महाज्ञेयं नारायणं महाज्ञेयं विश्वात्मानं परायणं विश्वात्मानं परायणं विश्वात्मानं परायणं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वन्नारायणः परः नारायणपरं ब्रह्म तत्त्वं नारायणः परः नारायणपरं ब्रह्म तत्त्वं नारायणः परः नारायणपरो ध्याता ध्यानन्नारायणः परः नारायणपरो ध्याता ध्यानन्नारायणः परः नारायणपरो ध्याता ध्यानन्नारायणः परः यच्च किञ्चिज्जगत्सर्वम् यच्च किञ्चिज्जगत्सर्वं यच्च किञ्चिज्जगत्सर्वं दृश्यते श्रूयतेऽपि वा दृश्यते श्रूयतेऽपि वा दृश्यते श्रूयतेऽपि वा यच्च किञ्चिज्जगत्सर्वं दृश्यते श्रूयतेऽपि वा यच्च किञ्चिज्जगत्सर्वं दृश्यते श्रूयतेऽपि वा यच्च किञ्चिज्जगत्सर्वं दृश्यते श्रूयतेऽपि वा సహస్ర శీర్షం దగ్గర నుంచి ఇక్కడ వరకు ఒకసారి మనం కలిపి చెప్పుకుందాం. सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वन्नारायणं देवमक्षरं परमं पदं
विश्वतः परमान्नित्यम् विश्वम् नारायणगुं हरिम् विश्वमेवेदम् पुरुषस्तद्विश्वमुपजीवति पतिम् विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम् नारायणम् महाज्ञेयम् विश्वात्मानम् परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरम् ब्रह्म तत्त्वम् नारायणः परः नारायणपरो ध्याता ध्यानम् नारायणः परः यच्च किञ्चिज्जगत् सर्वम् दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वम् अन्तर्बहिश्च तत्सर्वम् अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः व्याप्य नारायणस्थितः व्याप्य नारायणस्थितः अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुम् अनन्तमव्ययम् कविगुम् अनन्तमव्ययम् कविगुम् समुद्रेऽन्तं विश्वशम्भुवम् समुद्रेऽन्तम् विश्वशम्भुवम् समुद्रेऽन्तम् विश्वशम्भुवम् अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवम् अनन्तमव्ययम् कविगुम् समुद्रेऽन्तम् विश्वशम्भुवम् अनन्तमव्ययम् कविगुम् समुद्रेऽन्तम् विश्वशम्भुवम् पद्मकोशप्रतीकाशगुम् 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 हृदयं चाप्यधोमुखम् हृदयं चाप्यधोमुखम् हृदयं चाप्यधोमुखम् पद्मकोशप्रतीकाशगुम् हृदयं चाप्यधोमुखम् पद्मकोशप्रतीकाशगुम् हृदयं चाप्यधोमुखम् पद्मकोशप्रतीकाशगुम् हृदयं चाप्यधोमुखम् अधो निष्ट्यावितस्त्यान्ते अधो निष्ट्यावितस्त्यान्ते अधो निष्ट्यावितस्त्यान्ते नाभ्यामुपरि तिष्ठति नाभ्यामुपरि तिष्ठति नाभ्यामुपरि तिष्ठति अधो निष्ट्यावितस्त्यान्ते नाभ्यामुपरि तिष्ठति अधो निष्ट्यावितस्त्यान्ते नाभ्यामुपरि तिष्ठति अधो निष्ट्यावितस्त्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति ज्वालमालाकुलं भाति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् विश्वस्यायतनं महत् विश्वस्यायतनं महत् ज्वालमालाकुलं भाति विश्वस्यायतनं महत् ज्वालमालाकुलं भाति विश्वस्यायतनं महत् ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्तु सन्ततगुं शिलाभिस्तु सन्ततगुं शिलाभिस्तु लम्बत्याकोशसन्निभम् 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 सन्ततगुं शिलाभिस्तु लम्बत्याकोशसन्निभम् सन्ततगुं शिलाभिस्तु लम्बत्याकोशसन्निभम् सन्ततगुं शिलाभिस्तु लम्बत्याकोशसन्निभम् ఇక్కడ వరకు ఒకసారి అంతర్బహిష్ట తత్సర్వం నుంచి చెప్పుకుందాం.
तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवम् पद्मकोशप्रतीकाशगुं हृदयं चाप्यधोमुखम् अधो निष्ट्यावितस्त्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्तुलम्बत्याकोशसन्निभम् तस्यान्ते सुशिरगुं सूक्ष्मम् तस्यान्ते सुशिरगुं सूक्ष्मम् तस्यान्ते सुशिरगुं सूक्ष्मम् तस्मिन् सर्वं प्रतिष्ठितम् तस्मिन् सर्वं प्रतिष्ठितम् तस्मिन् सर्वं प्रतिष्ठितम् तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः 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 तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः सोऽग्रभुग्विभजन्तिष्ठम् सोऽग्रभुग्विभजन्तिष्ठन् सोऽग्रभुग्विभजन्तिष्ठन् आहारमजरः कविः आहारमजरः कविः आहारमजरः कविः आहारमजरः कविः आहारमजरः कविः आहारमजरः कविः सोऽग्रभुग्विभजन्तिष्ठन्नाहारमजरः कविः सोऽग्रभुग्विभजन्तिष्ठन्नाहारमजरः कविः सोऽग्रभुग्विभजन्तिष्ठन्नाहारमजरः कविः तिर्यगूर्ध्वमधशायी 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 रश्मयस्तस्य सन्तता रश्मयस्तस्य सन्तता रश्मयस्तस्य सन्तता तिर्यगूर्ध्वमधशायी रश्मयस्तस्य सन्तता तिर्यगूर्ध्वमधशायी रश्मयस्तस्य सन्तता तिर्यगूर्ध्वमधशायी रश्मयस्तस्य सन्तता सन्तापयति स्वम् सन्तापयति स्वम् सन्तापयति स्वम् देहमापादतलमस्तकः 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 सन्तापयति स्वं देहमापादतलमस्तकः सन्तापयति स्वं देहमापादतलमस्तकः सन्तापयति स्वं देहमापादतलमस्तकः మనం ఒకసారి తస్యాంతే సుశిరగుం సూక్ష్మం అక్కడి నుంచి ఇక్కడి వరకు కలిపి చెప్పుకుందాం. तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः सोऽग्रभुग्विभजन्तिष्ठन्नाहारमजरः कविः तिर्यगूर्ध्वमधशायी रश्मयस्तस्य सन्तता सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा
तस्य मध्ये वह्निशिखा तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः अणियोर्ध्वा व्यवस्थितः अणियोर्ध्वा व्यवस्थितः तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्थात् नीलतो यदमध्यस्थात् नीलतो यदमध्यस्थात् विद्युल्लेखे वभास्वरा विद्युल्लेखे वभास्वरा विद्युल्लेखे वभास्वरा नीलतो यदमध्यस्थाद्विद्युल्लेखे वभास्वरा नीलतो यदमध्यस्थाद्विद्युल्लेखे वभास्वरा नीलतो यदमध्यस्थाद्विद्युल्लेखे वभास्वरा नीवारशोकवत्तन्वी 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 पीताभास्वत्यणूपमा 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 नीवारशोकवत्तन्वी पीताभास्वत्यणूपमा नीवारशोकवत्तन्वी पीताभास्वत्यणूपमा नीवारशोकवत्तन्वी पीताभास्वत्यणूपमा तस्या शिखाया मध्ये तस्या शिखाया मध्ये तस्या शिखाया मध्ये परमात्मा व्यवस्थितः परमात्मा व्यवस्थितः परमात्मा व्यवस्थितः तस्या शिखाया मध्ये परमात्मा व्यवस्थितः तस्या शिखाया मध्ये परमात्मा व्यवस्थितः तस्या शिखाया मध्ये परमात्मा व्यवस्थितः सब्रह्मा सब्रह्म सब्रह्म सशिवः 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 सहरिः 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 स इन्द्रः स इन्द्रः स इन्द्रः स अक्षरः स अक्षरः स अक्षरः परमस्वराट् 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 सब्रह्म स शिवः स हरिस्सेन्द्रः सोऽक्षरः परमस्वराट् सब्रह्म स शिवः स हरिस्सेन्द्रः सोऽक्षरः परमस्वराट् सब्रह्म स शिवः स हरिस्सेन्द्रः सोऽक्षरः परमस्वराट् ऋतगुं सत्यम् ऋतगुं सत्यम् ऋतगुं सत्यम् परं ब्रह्म पुरुषम् परं ब्रह्म पुरुषम् परं ब्रह्म पुरुषम् कृष्णपिङ्गलम् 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 ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षम् ऊर्ध्वरेतं विरूपाक्षम् ऊर्ध्वरेतं विरूपाक्षम् विश्वरूपाय वै नमो नमः विश्वरूपाय वै नमो नमः
विश्वरूपाय वै नमो नमः। ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। नारायणाय विद्महे नारायणाय विद्महे नारायणाय विद्महे वासुदेवाय धीमहि वासुदेवाय धीमहि वासुदेवाय धीमहि नारायणाय विद्महे वासुदेवाय धीमहि नारायणाय विद्महे वासुदेवाय धीमहि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् तन्नो विष्णुः प्रचोदयात् तन्नो विष्णुः प्रचोदयात् ఒకసారి మనం తస్యాంతే సుషిరగుం సూక్ష్మం అక్కడి నుంచి చివరి వరకు కలిపి చెప్పుకుందాం. तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः सोऽग्रभुग्विभजन्तिष्ठन्नाहारमजरः कविः तिर्यगूर्ध्वमधः शायीरश्मयस्तस्य सन्तता सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्ताद्विद्युल्लेखे वभास्वरा नीवारशूकवर्तन्वी पीताभा स्वत्यणूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिश्रेन्द्रः सोऽक्षरः परमस्वराट् ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्. ఇప్పుడు మనం నారాయణ సూక్త మంత్రాన్ని మొట్టమొదటి నుంచి చివరి వరకు పూర్తిగా చెప్పుకుందాం. ఓం धाता पुरस्ताद्यमुदा जहारा शक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वन्नारायणं देवमक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वन्नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम् नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरो ध्याता ध्यानं नारायणः परः यच्च किञ्चिज्जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवम् पद्मकोशप्रतीकाशगुं हृदयं चाप्यथोमुखम्
अधो निष्ट्यापितस्त्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्तुलं वत्याकोशसन्निभम् तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः सोऽग्रभुग्विभजन् तिष्ठन्नाहारमजरः कविः तिर्यगूर्ध्वमधः शायीरश्मयस्तस्य सन्तता सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अनीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्ताद्विद्युल्लेखे वभास्वरा नीवारशूकवत्तन्वी पीताभास्वत्यणूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिस्रेन्द्रः सोऽक्षरः परमः स्वराट् ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः కార్యక్రమాన్ని ముగించే ముందు క్షమా ప్రార్థనా మంత్రాన్ని చెప్పుకుందాం. వచ్చే భాగంలో మరొక చక్కని మంత్రంతో తిరిగి వేదం ట్యూటర్లో కలుసుకుందాం. ఓం యదక్షరపదభ్రష్టం మాత్రాహీనం తు యద్భవేత్ తత్సర్వం క్షమ్యతాం దేవా నారాయణ నమోऽस्तुते విసర్గబిందుమాత్రాణి పదపాదాక్షరాణి చ న్యూనాని చాతిరిక్తాని క్షమస్వ సాయీశ్వర అపరాధసహస్రాణి క్రియంతే హర్నిశం మయా దాసోయమితి మాం మత్వా క్షమస్వ సాయీశ్వర అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్యభావేన రక్ష రక్ష సాయీశ్వర హరి ఓం తత్సత్ శ్రీ సాయీశ్వరార్పణమస్తు. ఓం శాంతి శాంతి శాంతి.